ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 22 श्लोका 4। दुराशयस्य अपि तदा तु अनिर्गत दुराशयस्यापि तदा त्वनिर्गत दुराशयस्यापि तदा त्वनिर्गत। त्वदीय नाम अक्षरमात्र त्वदीय नामाक्षरमात्र वैभवात् त्वदीय नामाक्षरमात्र वैभवात्। दुराशयस्यापि तदा त्वनिर्गत त्वदीय नामाक्षरमात्र वैभवात्। दुराशयस्यापि तदा त्वनिर्गत त्वदीय नामाक्षरमात्र वैभवात्। पुरः अभिपेतुः पुरोभिपेतु भवदीयपार्षदाः पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटाः मनोरमाः चतुर्भुजाः पीतपटा मनोरमाः। पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। दुराशयस्यापि तदा त्वनिर्गत त्वदीय नामाक्षरमात्र वैभवात्। पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। दुराशयस्यापि तदा त्वनिर्गत त्वदीय नामाक्षरमात्र वैभवात्। पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। दुराशयस्यापि तदा त्वनिर्गत त्वदीय नामाक्षरमात्र वैभवात्। पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। दुराशयस्यापि तदा त्वनिर्गत त्वदीय नामाक्षरमात्र वैभवात्। पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः।